वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति षड्विंशतितमं सत्रम्। पूर्वतने सत्रे वयं कनीयस् शब्दविषये चिन्तनं कृतवन्तः। ततः अग्रे किम् अस्ति इति इदानीं परिशीलयामः। शुद्धिकौमुदी पुस्तके पृष्ठसङ्ख्या अस्ति 96। 96तमे पृष्ठे अस्ति, पठामः। अग्रिमं वाक्यम् अस्ति, अद्य प्रश्नोत्तरी स्पर्धा अस्ति। विद्यालयेषु महाविद्यालयेषु च अथवा अन्यत्रापि कदाचित् विविधाः स्पर्धाः आयोज्यन्ते। प्रतियोगिताः इति कथ्यन्ते, किन्तु ततोपि स्पर्धाः इति कथनं वरम् इति पूर्वमुक्तमासीत्। विविधाः स्पर्धाः भवन्ति। तासु अन्यतमा स्पर्धा भवति प्रश्नोत्तरी स्पर्धा। एवं वाक्यप्रयोगः अत्र कृतः अस्ति। अद्य प्रश्नोत्तरी स्पर्धा अस्ति। ग्रन्थकारः लिखति, प्रश्नोत्तरी इति अपशब्दः। तर्हि किं वक्तव्यं? प्रश्नोत्तरम् इति प्रयोक्तव्यम्। तर्हि प्रश्नोत्तरस्पर्धा अस्ति, प्रश्नोत्तरी स्पर्धा नास्ति, प्रश्नोत्तरस्पर्धा अस्ति इति वक्तव्यम्। किमर्थम् इति चेत् प्रश्नाः च उत्तराणि च एतेषां समाहारः प्रश्नोत्तरम्। समाहारद्वन्द्वे नपुंसकं स्यात् स नपुंसकम् इति सूत्रेण। अतः प्रश्नोत्तरम् इति रूपम्। पाणी च पादौ च एतेषां समाहारः पाणिपादम्। अतः एव पाणिपादं प्रक्षाल्य आगच्छतु इत्यादीनि वाक्यानि वदामः। यथा पाणिपादम् इत्यस्ति तथैव प्रश्नोत्तरम् इति रूपम्। न वयं समाहारद्वन्द्वसमासं न इच्छामः इति वदन्ति चेत् तदा ग्रन्थकारः वदति, यदि समाहारद्वन्द्वः न इष्यते तर्हि प्रश्नाः च उत्तराणि च प्रश्नोत्तराणि, तेषां स्पर्धा प्रश्नोत्तरस्पर्धा। तदापि न ईकारः प्रश्नोत्तरशब्दे। प्रश्नोत्तरी इत्युक्तमस्ति किल, ईकारसहितं रूपं, तद्रूपं सिद्धं न भवति। द्विगुसमासे तु अकारोत्तरपदे पदः द्विगुः स्त्रियाम् इष्टः इति वार्तिकेन स्त्रीत्वम्। ततः द्विगोः इति सूत्रेण ङीप् भवति। तस्मात् पञ्चानां वटानां समाहारः, तत्र तु पञ्चवटी इति रूपमस्ति। त्रयाणां लोकानां समाहारः त्रिलोकी इत्यादीनि रूपाणि सन्ति। प्रश्नोत्तरम् इत्यत्र तु न द्विगुः, द्विगुसमासं वयं कर्तुं न शक्नुमः। अत्र अर्थः भिन्नः भवति, तस्मात् ङीप् अपि न भवति। एतस्मात् कारणात् प्रश्नोत्तरी इति रूपं तु
असाधु एव। किन्तु समग्रे देशे व्यवहारे अस्ति प्रश्नोत्तरी स्पर्धा, भिन्न भिन्न प्रसंगेषु तस्य शब्दस्य प्रयोगः क्रियते। विद्यालयेषु प्रश्नोत्तरी स्पर्धा अस्ति। संस्कृत साहित्य विषये प्रश्नोत्तरी, प्रश्नोत्तरी क्रीडा इत्यादिकं प्रयुज्यते अस्माभिः। किन्तु जागरूकता वोढव्या। प्रश्नोत्तरी इति न भवति, प्रश्नोत्तरम्। अतः प्रश्नोत्तर स्पर्धा इति प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति शिवरामेण शिक्षाशास्त्री पठिता। अत्यन्तम् आधिक्येन व्यवहारे स्थितः एषः प्रयोगः। भवता किं पठितम् इति प्रश्नः क्रियते चेत् बहवः उत्तरं वदन्ति, मया शिक्षाशास्त्री पठिता। तादृशमेव इदं वाक्यमस्ति, शिवरामेण शिक्षाशास्त्री पठिता। शिक्षाशास्त्रं पठितम् इति कथनम् औचित्यम् आवहति। शिक्षाशास्त्री पठिता न, शिक्षाशास्त्रं पठितम्। यथा स्थितं तु इदं वाक्यम् आकुलितम् अस्ति। शिवरामेण शिक्षाशास्त्री पठिता इति वाक्यमस्ति किल, एतद् आकुलितम् अस्ति। न हि शिक्षाशास्त्री इत्येषः शब्दः स्त्रियां। शिक्षाशास्त्री पठिता इत्युक्तमस्ति किल, पठिता इत्युक्तमस्ति। शिक्षाशास्त्री शब्दः स्त्रीलिङ्गशब्दः नास्ति। शिक्षाशास्त्री पठिता इत्युक्तमस्ति, स्त्रीलिङ्गं न इति एकः दोषः। अतः पठिता इति प्रयोगः असाधुः। पुनः शिक्षाशास्त्री इति उपाधेः उपाधिमतः वा नाम, यः उपाधिः अस्ति तस्य उपाधेः नाम एव शिक्षाशास्त्री। शास्त्री इति कक्ष्या अस्ति, शास्त्री इति उपाधिः प्राप्यते। अनन्तरम् आचार्यः इति उपाधिः प्राप्यते। शास्त्रिकक्षायाः अनन्तरं शिक्षाशास्त्री इति कक्ष्या भवति। स च उपाधिः भवति शिक्षाशास्त्री इति उपाधिः। अनन्तरं शिक्षा आचार्यः इत्यपि उपाधिः अस्ति। अतः शिक्षाशास्त्री इति उपाधेः नाम अथवा उपाधिमतः वा नाम, यः तम् उपाधिं प्राप्तवान् भवति सः शिक्षाशास्त्री इति कथ्यते। एषः एव शिवरामः प्रथमं यस्य विषये वाक्यप्रयोगः कृतः अस्ति। अयं शिवरामः शिक्षाशास्त्रम् अधीतवान् अस्ति, अतः शिवरामः शिक्षाशास्त्री इति वक्तुं शक्यते। शिक्षाशास्त्री इति नाम उपाधेः उपाधिमतः वा भवति। तच्च पदम् इन्नन्तम्। शिक्षाशास्त्री पदं यदस्ति एतद् इन्नन्तं, शिक्षाशास्त्रिन् इति यः शब्दः अस्ति इन्नन्तः शब्दः, नकारान्तशब्दः। अतः तर्हि तस्य शब्दस्य द्वितीया विभक्तेः प्रयोगं करोमि इति मनसि आकलय्य, अतः शिक्षाशास्त्रिणं पठामि इति द्वितीयान्तप्रयोगं करोमि इति कश्चित् वदति चेत् शिक्षाशास्त्रिणम् इति स्यात् द्वितीयान्तप्रयोगः। पठनविषयः न उपाधिः। शिक्षाशास्त्री इति तु उपाधिः। सः उपाधिः
पठनविषयः नास्ति। शिक्षाशास्त्रिणं पठितुं न शक्नोति। किं पठितुं शक्नोति? शिक्षाशास्त्रं पठितुं शक्नोति। पठ्यते हि शास्त्रम्। अतः शिक्षाशास्त्रं पठितम् इति प्रयोगः औचित्यम् आवहति। एतद्विषये विशिष्य सर्वैः अपि छात्रैः जागरूकतया भवितव्यम्। बहूनां मुखात् एतद्वाक्यं श्रूयते। भवान् कुत्र किं पठति इति प्रश्नं पृच्छामश्चेत् अनुक्षणम् उत्तरम् आगच्छति, शिक्षाशास्त्री पठामि, मया शिक्षाशास्त्री पठिता इत्येवं श्रूयते। अवश्यं परिवर्तनं चिन्तनीयं। मया शिक्षाशास्त्रं पठ्यते। शिक्षाशास्त्रं पठामि अथवा उपाधेः एव नाम शिक्षाशास्त्री इति गृह्णीमः चेत् शिक्षाशास्त्रिकक्षायां पठामि, शिक्षाशास्त्रिकक्षायां पठामि एषः प्रयोगः भवितुमर्हति। शिक्षाशास्त्रं पठामि इति भवितुमर्हति। शिक्षाशास्त्री पठामि, शिक्षाशास्त्री पठिता इत्यादयः प्रयोगास्तु कथमपि न सिद्ध्यन्ति। अग्रिमं पृष्ठं 97तमं पृष्ठम् अस्ति, पश्यामः। सः मम विषये निर्लक्ष्यतया व्यवहरति। कस्यचित् ज्येष्ठस्य मेलनार्थं कश्चन गच्छति। एषः यदा गतवान् सः एतं प्रीत्या न स्वागतीकृतवान्। स्वागतीकरणं दूरे तिष्ठतु, तस्य दर्शनमेव न जातम् इतिवत् स्थितवान् सः। तदा सः वदति, सः मम विषये निर्लक्ष्यतया व्यवहरति, लक्ष्यमेव न ददाति इत्यर्थः। अत्रापि निर्लक्ष्यतया इति अस्थाने प्रयोगः। किं वक्तव्यम्? उपेक्षया इति वक्तव्यम्। मम विषये अवधानं न ददाति। कथं व्यवहरति इति चेत् अत्यन्तम् उपेक्षया व्यवहरति। उपेक्षया इति प्रयोक्तव्यम्। निर्लक्ष्य शब्दः उपेक्षापर्यायः न। निर्गतं लक्ष्यं यस्मात् सः भवति निर्लक्ष्यः, तन्नाम लक्ष्यहीनः। तस्य भावः निर्लक्ष्यता। एतस्मिन् वाक्ये लक्ष्यहीनतायाः न कापि प्रसक्तिः। उपेक्षा अत्र वक्तव्या अस्ति। मम विषये अवधानमेव न दत्तवान्, उपेक्षां कृतवान् इति वक्तुम् इच्छति। उपेक्षा एव अत्र वक्तव्या अस्ति। अतः उपेक्षया इति प्रयोगः एव साधुः। एवमेव सः मां निर्लक्षितवान् इति प्रयोगः अपि श्रूयते। तत्रापि उपेक्षितवान् इति प्रयोक्तव्यम्। सः मां निर्लक्षितवान् न, सः माम् उपेक्षितवान्, सा उपेक्षितवती एवं प्रयोक्तुं शक्यते, न तु निर्लक्षितवान् इति। अनन्तरमस्ति अग्रिमं वाक्यम्। अद्य देशस्य प्रधानी भाषणं करिष्यति। भानुवासरे अस्माकं देशस्य प्रधानमन्त्री भाषणं करिष्यति। कश्चन वदन्नस्ति, अद्य देशस्य प्रधानी भाषणं करिष्यति।
प्रधानी इति अयुक्तम्। किं वक्तव्यं तर्हि? प्रधानमन्त्री इति प्रधानः इति वा प्रयोक्तव्यम्। अद्य अस्माकं देशस्य प्रधानमन्त्री भाषणं करिष्यति अथवा देशस्य प्रधानः भाषणं करिष्यति, तथा वक्तव्यम्। प्रधानः नाम प्रमुखः, प्रधानः प्रमुखः, मन्त्री प्रधानमन्त्री। मन्त्रिशब्दः यदि न इष्यते तर्हि प्रधानः इत्यपि प्रयोगः शक्यः। देशस्य प्रधानः। प्रधानी इति इन्नन्तं पदं न प्रयुक्तपूर्वं, कुत्रापि प्रयुक्तं नास्ति। प्रधानः अस्य अस्ति इति प्रधानी इति अर्थः उपवर्णनीयः स्यात्। प्रधानी इत्येव अहं वदामि इति कश्चन अनुरोधं करोति चेत् कथम् अर्थं संगमयति? धनी, गुणी इत्यादयः शब्दाः सन्ति। धनम् अस्य अस्ति इति धनी, गुणाः अस्य सन्ति इति गुणी। तथैव प्रधानः अस्य अस्ति इति प्रधानी इति वक्तव्यं भवति। तदा तु प्रधानयुक्तः इति अर्थः सिद्ध्यति। तस्मिन् अर्थेपि तस्य प्रयोगस्य असत्वात् तस्य प्रयोगस्य परिहारः एव वरम्। कुत्रापि तादृशः प्रयोगः कृतः न दृश्यते। तस्मात् कारणात् तस्य प्रयोगः एव श्रेयसे इति ग्रन्थकारस्य स्पष्टः अभिप्रायः। एतादृशानि बहूनि वाक्यानि बहूनां मुखात् श्रूयन्ते, अतः एव संगृह्य तेषां विषये कथनं कृतमस्ति। अग्रिमम् एकं तादृशमेव वाक्यमस्ति। मातृभाषा प्रभावकारणतः एषः दोषः बहुत्र सम्भवति। तादृशं दोषपूर्णम् अग्रिमं वाक्यमस्ति। शत्रवः षड्यन्त्रं कुर्वन्तः सन्ति, येन केनचित् उपायेन अस्माकं देशस्य नाशः करणीयः इति चिन्तयन्तः शत्रवः षड्यन्त्रं कुर्वन्तः सन्ति। अस्माकं मातृभाषायाम् एतस्य शब्दस्य एतस्मिन् अर्थे प्रयोगः अस्ति, अङ्गीकरोमि, किन्तु संस्कृते तु तथा भवितुं नार्हति। षड्यन्त्रम् इति अस्थाने। तर्हि किं वक्तव्यं? कुतन्त्रम् इति प्रयोक्तव्यं। कुतन्त्रं कुर्वन्तः सन्ति शत्रवः। किमर्थम् इति चेत् षड्यन्त्रम् इति शब्दः एव व्युत्पन्नः न भवति। षड्यन्त्रम् इति शब्दः स्वयमेव व्युत्पन्नः एव न भवति। षण्णां यन्त्राणां समाहारः षड्यन्त्रम्। इदमिदानीं समाहारद्वन्द्वविषये उक्तं किल? पाणी च पादौ च एतेषां समाहारः पाणिपादं। तद्वत् किञ्चित् षण्णां यन्त्राणां समाहारः षड्यन्त्रम् इति विग्रहः यदि उच्यते, एवं विग्रहे उक्ते सति षड्यन्त्री इति रूपं स्यात्। संख्या पूर्वो द्विगुः इति कृत्वा त्रयाणां लोकानां समाहारः पुनः त्रिलोकी इति तत्र यथा कृतमस्ति, तद्वद् षण्णां यन्त्राणां समाहारः षड्यन्त्रम् इति कुर्मः चेत् षड्यन्त्री, द्विगुसमासः कृतः चेत् षड्यन्त्री इति रूपं भवेत्। अन्यच्च
तादृशः अर्थः अपि अत्र न अभिप्रेतः। शत्रवः षड्यन्त्रं कुर्वन्ति, किं षड् यन्त्राणि गृहीत्वा तेषाम् आधारेण किमपि कुर्वन्तः सन्ति इति अर्थः अस्ति किं? नास्ति। सः अर्थः अपि अभिप्रेतः नास्ति। जयादिनिमित्तं वाममार्गेण उपायः यः चिन्त्यते सः निर्देष्टुम् इष्टः अत्र। तेपि जयं प्राप्तुम् इच्छन्ति। ऋजुमार्गेण युद्धं कृतं चेत् जयः न सिद्ध्यति इति ते जानन्ति। तदर्थं वाममार्गेण प्रयत्नं कुर्वन्तः सन्ति इति वक्तुम् इच्छति वक्ता। सः अर्थस्तु न सिद्ध्यति। तस्मात् कारणात् अस्मिन् अर्थे कुतन्त्र शब्दः प्रयोक्तव्यः। किञ्चित् तन्त्रमस्ति, तच्च तन्त्रं कीदृशम् इति चेत् कुत्सितं तन्त्रमस्ति, कुतन्त्रमस्ति। अतः कुतन्त्रः इति वक्तुं शक्यते। कुतन्त्रं, कुतन्त्रशब्दः प्रयोक्तव्यः। कुत्सितं तन्त्रं कुतन्त्रं। तन्त्रपदस्य उपायः, व्यवहारः इत्यादयः अर्थाः सन्ति। अतः षड्यन्त्रं कुर्वन्ति शत्रवः इति प्रयोगः न करणीयः। बहूनां मुखात् एतद्वाक्यं निस्सरति, श्रुतमपि। मातृभाषा प्रभावः तत्र कारणं। संस्कृते तु तथा न भवति। तस्मिन् अर्थे कुतन्त्रम् इत्येव अस्माभिः प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति। पुस्तकस्य आवश्यकता नास्ति मम। शुद्धिकौमुदीं पठितुं सर्वे शुद्धिकौमुदी पुस्तकं क्रीत्वा स्वहस्तेन धृत्वा सज्जाः भवन्तु इति वयम् अपेक्षां तु कुर्मः। येन शिक्षणम् उत्तमं भवति इति अपेक्षामहे। केचन वदन्ति मम पुस्तकस्य आवश्यकता नास्ति। आवश्यकता इति प्रयोगः न दोषाय। मम पुस्तकस्य आवश्यकता नास्ति इति वाक्यं शुद्धमेव। इत्युक्ते पुस्तकस्य आवश्यकता नास्ति इति मम आशयः नास्ति। एतादृश अध्ययनाय हस्ते पुस्तकम् अस्ति चेदेव अधिकः लाभः। आवश्यकता इति यः शब्दः अत्र प्रयुक्तः अस्ति तद्विषये चिन्तनं क्रियमाणम् अस्ति। आवश्यकता इति प्रयोगः न दोषाय। अतः पुस्तकस्य आवश्यकता नास्ति इति वाक्यं तु शुद्धमेव। अत्र आवश्यकता इति शब्दविषये एव पूर्वपक्षः क्रियते आरम्भे। आवश्यकता इति असमीचीनः शब्दः पूर्वपक्षः इदानीम् उच्यते। आवश्यकता शब्दः कथं निष्पन्नः इति चेत् अवश्यं भावः आवश्यकम्। अत्र भावे उञ् प्रत्ययः, तस्य पुनः अक आदेशः भवति। आवश्यक शब्देन एव भावस्य उक्तत्वात् पुनः भावार्थे तल् प्रत्ययेन नार्थः इति वदन्ति केचन। आवश्यकता इति शब्दः परिशील्यताम्। आवश्यकम् इति किञ्चिदस्ति, तदनन्तरं तल् प्रत्ययः योजितः अस्ति आवश्यकता।
तल् प्रत्ययः कस्मिन् अर्थे भवति? तस्य भावः त्वतलौ इति। अतः तस्य भावः इत्यर्थे तल् प्रत्ययः योजितः अस्ति इति वदामः। किन्तु आवश्यक इत्यस्मिन् शब्दे एव भावार्थे एव प्रत्ययः अस्ति। सः कः प्रत्ययः इति चेत् भावार्थे उञ् प्रत्ययः। अवश्यं भावः आवश्यकः, भावार्थे एव उञ् प्रत्ययः, तेन आवश्यक शब्दः सिद्धः अस्ति। तस्मिन्नेव अर्थे पुनः तल् प्रत्ययस्य लगनं कृत्वा आवश्यकता इति साधयन्ति भवन्तः। एतत् कथं सिद्ध्यति इति पूर्वपक्षः अस्ति। अतः आवश्यकता शब्दस्य असाधुत्वं मन्यन्ते ते। ये आक्षेपं कुर्वन्ति तेषां मतम् एतदस्ति। आवश्यक शब्दः धर्मपरः इति तेषां कथनस्य सारः। आवश्यक शब्दः एव धर्मपरः अस्ति इति केषाञ्चित् कथनम्। किन्तु वयं तथा न वदामः। आवश्यक शब्दः धर्मीपरत्वेनापि बहुधा दृश्यते। कथम् इति चेत् शेषाधिकारस्तावत् आवश्यकः। शेषाधिकारः आवश्यकः इति तत्त्वबोधिनी व्याख्यायां प्रयोगः कृतः अस्ति शेषे इति सूत्रे। तथैव शादीनां निवृत्त्यर्थम् अपि अधिकारः आवश्यकः। एतदपि तत्त्वबोधिनी व्याख्यायामेव एषः प्रयोगः कृतः अस्ति शेषे इति सूत्रे। पुनः तृतीया समासोऽपि आवश्यकः इति तु अन्ये। तृतीया समासः आवश्यकः, समासः आवश्यकः इति तत्त्वबोधिनी व्याख्यायां पूर्वसदृश इत्यादि सूत्रस्य व्याख्यानावसरे एवं त्रीणि उदाहरणानि प्रदर्श्य एतेषु त्रिषु प्रसंगेषु आवश्यक शब्दस्य धर्मीपरत्वेन प्रयोगः कृतः अस्ति इति ग्रन्थकारः दर्शयति। अनन्तरं वदति एतेषु त्रिषु अपि आवश्यक शब्दस्य धर्मपरत्वं स्फुटम्। धर्मीपरत्वं स्फुटम्। धर्मीपरत्व अभावे समानविभक्तिकत्वम् अनुपपन्नं स्यात्। यदि धर्मीपरत्वं नास्ति इति वदामः तर्हि अनयोः शब्दयोः विशेषणविशेष्यभावः समानविभक्तिकत्वम् एतद् न सिद्ध्यति। तर्हि आवश्यकता इति शब्दस्य विषये चिन्तनं वयं कर्तुम् आरब्धवन्तः। आवश्यकता इति शब्दस्य प्रयोगः कुत्रापि अस्ति वा इति अग्रिमः प्रश्नः भवति। ग्रन्थकारः वदति आवश्यकता इति शब्दस्य प्रयोगः कदाचित् न दृष्टः भवेत्, किन्तु आवश्यकत्व शब्दस्य प्रयोगः अस्ति। सः वदति आवश्यकत्व प्रयोगः यथा तस्येदम् इत्यादौ ग्रहणाभावाय तदावश्यकत्वात्। बालमनोरमा व्याख्यायां शेषषष्ठी प्रकरणे ग्रहणलाभाय तदावश्यकत्वात् तत्रैव पुनः अतः तेषु समासविधानस्य आवश्यकत्वात्। तद् विभाषा इत्यस्य व्याख्याने बालमनोरमायाम्। अतः
आवश्यकत्वात् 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 इति त्रयः प्रयोगाः प्रदर्शिताः सन्ति। अत्र त्रिषु अपि वाक्येषु आवश्यकत्वप्रयोगः कृतः अस्ति। आवश्यकत्वपदस्य आवश्यकतापदस्य च समानार्थकत्वम्। आवश्यकत्वम् आवश्यकता द्वयोः अपि शब्दयोः अर्थः समानः। कथम् इति चेत् उभयत्रापि तस्य भावः इत्येव अर्थः। तस्य भावः त्वतलौ इति सूत्रम्। आवश्यकत्वम् इत्यत्र त्वप्रत्ययः, आवश्यकता इत्यत्र तल् प्रत्ययः, अर्थस्तु समानः एव। यदि आवश्यकता इत्येतत् अयुक्तं तर्हि बालमनोरमायां प्रयुक्तस्य आवश्यकत्वपदस्यापि अयुक्तता वक्तव्या भवेत्। तस्मात् आवश्यकता इति तु साधुः एव, संशयः नास्ति। आवश्यकता इति वयं निस्सङ्कोचतया प्रयोक्तुं शक्नुमः। उभयोरपि साधुत्वप्रकारः इत्थं दर्शयितुं शक्यः। प्रयोगं कुर्मः, साधुत्वं कथम् इति प्रश्नः क्रियते चेत् एवं साधुत्वप्रकारः दर्शयितुं शक्यः। अवश्यं भावः आवश्यकं, भावे उञ् प्रत्ययः। आवश्यकम् अस्य अस्ति इति आवश्यकः, आवश्यकम् अस्य अस्ति इति आवश्यकः। एषः शब्दः अर्श आदिभ्यः अच् इति सूत्रेण मत्वर्थः अच् प्रत्ययः। आवश्यक शब्दात् अनन्तरम् अच् प्रत्ययः। सः प्रत्ययः कस्मिन् अर्थे भवति इति चेत् मत्वर्थे, मतुप् इत्यर्थे भवति। आवश्यकवान् इत्यर्थः फलितः भवति। तस्मात् शेषाधिकारः आवश्यकः इत्यादयः प्रयोगाः सिद्धाः भवन्ति। इत्थं व्युत्पादितात् आवश्यकशब्दात् मत्वर्थीय अजन्तात् त्वप्रत्यये आवश्यकत्वम् इति, तल् प्रत्यये च आवश्यकता इति च सिद्धम्। तदा बालमनोरमा पंक्तिरपि युक्ता एव। किञ्चित् स्पष्टीकर्तुम् इच्छामि। कुत्रचित् मत्वर्थे अच् प्रत्ययस्य प्रयोगः क्रियते। प्रसिद्धम् एकम् उदाहरणं स्मरामि। कालिदासस्य रघुवंशमहाकाव्ये प्रसिद्धः श्लोकः एषः अस्ति। अन्येद्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः। तद् न अन्य श्लोकः अस्ति। कालिदासः वदति वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुमृषेर्मुमोच। वसिष्ठमहर्षिः किं कृतवान् इति चेत् दिलीपं धेनोः रक्षणं करणीयम् इति सर्वं सः निर्णीतवान्, आदिष्टवान्। दिलीपः तद् कार्यं करिष्यामि इति अङ्गीकृतवान्। अनन्तरदिने दिलीपः किं कृतवान् इति चेत् महर्षेः वसिष्ठस्य धेनुं वनाय सः मुक्तवान्। नन्दिनीं धेनुं सः मुक्तवान्। कीदृशीं धेनुं मुक्तवान् इति चेत्
वनाय पीत प्रतिबद्धवत्सां यशोधनो धेनुमृषेर्मुमोच इति श्लोकस्य पंक्तिः अस्ति। यदा सा नंदिनी धेनुः पीत प्रतिबद्धवत्सा आसीत् तदा तां धेनुं वनाय सः मुक्तवान्। नंदिन्याः सः वत्सः अस्ति। सः वत्सः इदानीं दुग्धं पीतवान् अस्ति। तदनन्तरं सः वत्सः गोष्ठे बद्धः अस्ति। तादृशः वत्सः यस्याः अस्ति सा नंदिनी भवति पीत प्रतिबद्ध वत्सा। पीतश्च प्रतिबद्धश्च पीत प्रतिबद्ध वत्सः इति विग्रहवाक्यं तत्र दर्श्यते। सः वत्सः पीतः कथं भवति? पीतं तु भवति क्षीरम्। वत्सः स्वयं पीतः भवितुं नार्हति, सः क्षीरं पिबति। वत्सः प्रतिबद्धः एतद् अङ्गीक्रियते, क्लेशः एव नास्ति, सः वत्सः प्रतिबद्धः अस्ति। किन्तु वत्सः पीतः कथम् अभवत्? दुग्धं पीतं भवितुमर्हति, वत्सः पीतः कथं भवति इति प्रश्नः आयाति। किन्तु तत्र मल्लिनाथः स्पष्टीकरणं करोति। पीतशब्दस्य अर्थः पीतम् अस्य अस्ति इति पीतः। पीतं नाम पानम् इत्यर्थः। अर्ष आदिभ्यः अच्, अतः पीतम् अस्य अस्ति इति पीतशब्दः अस्ति। अर्ष आदि अजन्तः शब्दः सः अस्ति। तस्मात् कारणात् पीतः इत्युक्ते यस्य पानम् अस्ति सः पीतः। अतः सः वत्सः पीतः अपि अस्ति, तथैव सः वत्सः प्रतिबद्धः अस्ति। पीतश्च प्रतिबद्धश्च। तत्र पीतशब्दस्य साधनप्रकारः एवं दर्शितः अस्ति, अर्ष आदिभ्यः अच इति। एवमेव अत्रापि आवश्यकशब्दस्य साधनावसरेपि इदानीम् अन्ते उक्तं वाक्यं पठामः। अवश्यं भावः आवश्यकं, भावे उञ् प्रत्ययः अङ्गीकृतमेव। आवश्यकम् अस्य अस्ति इति पुनः आवश्यकः, आवश्यकम् अस्य अस्ति इति आवश्यकः। पीतम् अस्य अस्ति इति पीतः इति यथा उक्तमस्ति तथैव आवश्यकम् अस्ति इति आवश्यकः इति अर्ष आदिभ्यः अच् इत्यनेन अच् प्रत्ययं स्वीकुर्मः चेत् आवश्यकता इति साधने कोऽपि क्लेशः नास्ति। बालमनोरमायामेव एवम् उक्तमस्ति इति कारणतः वयं निस्सन्देहम् अस्य प्रयोगं कर्तुं शक्नुमः। अतः मम पुस्तकस्य आवश्यकता अस्ति, अस्यां कक्षायां पुस्तकस्य महती आवश्यकता अस्ति इत्यादीन् प्रयोगान् कर्तुं शक्नुमः। केषाञ्चित् मुखात् कदाचित् आवश्यकता इत्यपि श्रूयते। आवश्यकता तत्तु कथमपि न भवति, आवश्यकता इत्येव वक्तव्यम् इति अग्रिमः विषयः। अग्रिमं वाक्यमस्ति इति एषः विषयः। अग्रिमं वाक्यमस्ति शुद्धिकौमुदी पुस्तके 99तमं पृष्ठम्। सः देशसेवायै स्वात्मानं समर्पितवान्। ग्रन्थकारः लिखति स्वात्मानम् इति प्रयोगः अस्थाने, आत्मानम् इति प्रयोगः साधुः। सः देशसेवायै आत्मानम् अर्पितवान्, पर्याप्तम्। आत्मानम् इति प्रयोगः साधुः। किमर्थम् इति चेत् आत्म स्वशब्दयोः
समानः अर्थः। एकत्र आत्मन् शब्दः अस्ति, अन्यत्र स्वशब्दः अस्ति, द्वयोः अपि अर्थः समानः। समानार्थकानि पदानि एकस्मिन्नेव वाक्ये न प्रयुज्यन्ते, तेषु अन्यतमः प्रयुज्यते। स्वशब्दः प्रयुज्यताम् अथवा आत्मशब्दः प्रयुज्यताम्। अतः अत्र स्वशब्दस्य परित्यागः करणीयः, आत्मानम् इति प्रयोगः करणीयः। आत्मशब्दं परित्यज्य स्वशब्दमात्रस्य प्रयोगः अपि कर्तुं शक्यः। तोपरि विद्यमानं वाक्यं सः देशसेवायै स्वं समर्पितवान् इति वक्तुं शक्यते, अथवा सः देशसेवायै आत्मानं समर्पितवान् इति वा वक्तुं शक्यते। द्वयोर्मध्ये एकतरस्य शब्दस्य प्रयोगः क्रियतां, न तु द्वयोरपि इति। स्वशब्दस्य आत्मीयः इत्यपि अर्थः अस्ति, तथापि आत्मनः स्वेति विशेषणम् अत्र न औचित्यम् आवहति। एतावदुक्त्वा अद्यतनं पाठं समापयामि। नमो नमः।